You can unmute yourself. Yes. ओम श्री गणेशाय नमः। श्रीमन्नारायणीयं ध्यानम्। ओम श्री गुरुभ्यो नमः। हरिः ओम। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्री हयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। श्री महासरस्वत्यै नमः। उमा कोमलहस्ताब्ज संभावितललाटकं हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्वजं। वेट्रिवेल् मुरुगनकहरो हर हर हरो हर। भूतनाथ सदानंद सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामिये शरणमय्यप्पा कोमलं पूजनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। सायंकाले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणाङ्गं सुरवरगणिका मोहनापाङ्गमूर्तिं सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्या सहस्रैः वन्देऽहं रासकेलीरतमतिसुभगं पश्य गोपालकृष्णम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामं श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्दा। मोक्षाभिसारमय भागवताख्यदत्नो नारायणीय नवनीतमहो गृहीत्वा मायामयौगपरितप्तजनाय योगात् नारायण अवनिसुराय नमोऽस्तु तस्मै। गंगा गीता च गायत्री च तुलसिका गोपिका चन्दनन्त सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतानश्चापि यज्ञानपि कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यपि तदुरिषयस्तेषु मां सज्जयेथाः। हरये नमः। गोपिका जीवन स्मरणं गोविन्द गोविन्द। श्री पोन्नु गुरुवायूरप्पने शरणम्। आनंद चिन्मयने शरणं। चोटानिक्कर भगवती अम्मये शरणं। नारायण अखिल गुरु भगवन् नमस्ते। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः।
सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वात् यदच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतरौ सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधाय कौ सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारं लावण्यस्यैकसारे सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुताकारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजां इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चे जीवा कथौ वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितान् कामानजस्रन् विदरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तो शक्रवाटी द्रुममभिलषति व्यर्थमर्थिर्व्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मनस्थो विशेषादैश्वर्याधीश्यतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्यास्त्वं चात्मा राम एवेत् यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यो शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारवीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अंगा सदा श्रीरखिल विदसि न क्वापि ते संगवार्ता तद्वाता गारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहा अंकित श्रीमता शंखारि पंकेरुहां कांचित् कांचन कांचिलांचितलसत् पीतांबरालंबिनी मालंबे विमलांबुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णु विभो तत्तादृं मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन् नास्ते स्वभक्तेष्वपि तेनास्यापत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेम स्थैर्यमयाद चापल बलात् चापल्य वातोदभूत्
लक्ष्मीस्तावकरामणीयकहृतैवेयं परेशस्तिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनास्तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्तादरा। एवं भूतमनोज्ञतानवसुधा निष्यन्द सन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम्। सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् दृशोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्शममेव विश्वपुरुषैरभ्यारमावल्लभ। निष्कामन्नियतः स्वधर्मचरणै यत्कर्म योगाभिधम् तदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसि श्रेयसि। त्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपथेऽथवाप्युचितता मायान्ति किं तावता। सृष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर। हन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः। चरन्तो ये भक्ता स्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम्। भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं वचन विवत्स्यामि विजने। कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती। न के लोकेऽस्मिन् न निशमैः शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते। मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः। चरन्तीश स्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्ना किमपरम्। भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका। न चेद्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम्। भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी। पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं विशति किमतः प्रार्थ्यमपरम्। विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ।
भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणौ श्रवणमपि ते चारुचरिते प्रभूताधिव्यधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रो माञ्चो गलितबहुहर्षो शृणिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवन् स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तो तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधात् प्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिर्व्यक्तं मतिमुतिनिषेवा विरचयन् कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथा परत्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरादृतामुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन् मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपं मयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युता वारभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मंशु मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयेरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरलवक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपथं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोत्थमहारालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम्।
व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृत प्रक्षये विकृतौ त्वय्यागतायान्वयम् नो मृत्युश्च तदा मृदं च समभून्नान्नो न रात्रे स्थिति तत्रैकस्त्वमशिष्यतः किल परा नन्दः प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं ओ चिल्लीलारति मे युषि त्वयि तदा तेषान्नैव वदन्त्य सत्त्वमयि भो एवं च द्विपरार्थ काल विकता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुषे त्रिभुवनि भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टुं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुस्तस्या सहायक्रिया माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो प्रदीपतोऽपि जीवो विवापोषिताथपवत् संजोदिता च स्वयं तत्व सोऽहं त्रिविधता तेजसदोदशेन्द्रियगण तत्तामसांशा सोमरुत्पुरपते शब्दो जयबलात् शब्दाद्योम ततस्तसर्जित विभो स्पर्शन्ततो मारुतम् तस्माद्रूपतो पूर्वपूर्वकालनाथाद्याद्य धर्मान्वितम् भूतग्रामन् त्वमेव भवन् प्रागाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाश्च जातः पृथङ् नो शेकुर्भुवनाण्ड निर्मितिवितौ देवैरमीभिस्तथा त्वन्नानाविधसूक्तिभिर्नुदगुणस्तत्त्वान्यमुन्याविशन् चेष्टाशक्तिमुदीर्य तानि खडयन् हैरण्यमण्डं व्यथा अण्ढन् तत् खलु पूर्वसृष्टाले सहस्रं समाः निर्विन्दन्न विराडाह्वम् सहस्रैस्रैकृपामूर्धनि वहै निःशेष जीवात्को समान
एवं चतुर्दश जगन्मयताङ्गकस्य पादोत्थदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलो वितलातले ते शोणीतलं जघनमम्बरमङ्गनाभेर्वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु हालौ शिरस्तवं समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितमस्ते तद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन्द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे कर्णो दिशोश्रीयुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्राम् माया विलासहसितं श्वसितं समीरो जिह्वाजलौ वचनमीशशामुखरन्ध्रमग्निर्देवा भुजत्सनयुगं तव धर्मदेवः पृष्ठं तव धर्म इह व्यक्तमेव हृदयः वसन्तु सन्ध्ये शिवः प्रजापतिरसौ वृषणौ क्षोणीतलङ्घ्नाः पदयोर्नखास्ते हस्तयोष्टसैन्धवं मुखागमनन्तु कालः विप्राद्युग्मचरणं करुणाबुद्धेते संसारचक्रमयस्ते नाड्यसरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुष्ये विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनस्तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यंशं सन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनमाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् क्वं जगतां पतेत पतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् ओसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ते दिव्या जनास्तत्ते धामरिदस्त सर्वमशलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे
तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदीप्राकृति श्रीवत्साङ्कितमात्रकौस्तुभमणिच्छायारुणङ्कारणं विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशामावृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृत संभ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषतं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे पाताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तौ समुदैरयः स भगवन्मुल्लासयोल्लाघताम् एवं तावत् प्राकृतः प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदात् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजने बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं त्वसृष्टे नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्या सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदब्दमधुना स्ववयोधरूपम् एकं पराधमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासात् दिनावसाने च सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुस्तदेदमेकार्णवमास विश्वं तवैव वेषे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयेत् त्वामखिल विश्वनाथ विबुध्य च त्वं जलगर्भशायीन् विलोक्य लोकानखिलान् प्रलीलात् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीया दैनाभिरन्द्रादुदं चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुहकुङ्मलं ते कलेबरातोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वाधामभिर्ध्वान्तमलं न्यकृन्तत् संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यच्छते सरोजे सपद्मजन्मा विधिराविरासि स्वयं प्रबुद्धाखिल वेदराशिम् अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिम् निरुन्धि वातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो चितस्वकमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुजा बुधिदमित्यनालोकयन्
तदीक्षण कुतूहलात् प्रतिदृशं विवृत्ताननश्चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुनालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेदिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स योगबलविद्यया समवरूढवान् प्रौढधी स्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः स कलनालिका विवरमार्गगो मार्गयन् प्रियस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिफलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्प्रबोधविशदीः कृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्टपरितुष्टदीर्भुजगभोगभागाश्रयम् किरीटमुकटोल्लसत् कटकहारकेरूयर्युं मणिस्फुरति मेखलं सुपरवीतपीताम्बरं कलाय कुसुमप्रभं करतलोल्लसत् कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्या दृशोः कुरुष्व धियमासु मे भुवन निर्मितौ कर्मठामिति द्रुहिण वर्णितस्तु गुणवंशि पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधिनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधामुदितचेतसं वेदसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरा नवापि च तपो बलं मतिबलं च पूर्वाधिकम् उदीक्ष किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः वैकुण्ठवर्धितबलोऽथ भवत्प्रसादादम्भोजयोनिरसृजत् किल जीवदेहान् तास्नूनि भूर्हमयानि तथा स्थिरश्चान् जातिन् मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिर्यरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांस सृष्ट्वा उद्दामतामस पदार्थविदानदूनस्तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकौ सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृहर्णवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धितोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहा विरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्घसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा
तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैरुद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिमम स्वृद्धिम् अप्नाप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् क्रमेण सर्गे परिवर्धमाने कदा दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोजनैः श्रेयसकाननाद्यैरनेकवापी मणिमन्दिरैश्च अनुपमं तं भवतो निकेतम् मुनीश्वराः प्रापुरतीदकक्ष्याः भवद्विदृक्षून् भवनौ विविक्षून् स्वास्थौ जयस्तान् विजयोऽप्यरुन्धा तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशक्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्ति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुरानन्दयन् स्थानभिराममूर्त्या प्रसाद्यगीर्भिस्तुवतो मुनीन्द्रानन्यनाथावथ पार्षदौ तौ सौराभयोगेन भवैस्त्रिभिर्मामुपेतमित्यात् कृतकृपण्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ द्वितौ द्वौ सन्ध्यासमुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिबुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा निरुन्धा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्याङ्क्ष्मौ सलिले निमज्य चचार गर्वादिनदं गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्रामगवेषयां स्वां भक्तैकस्य कृपानिधे त्वं निरुन्धिरोगान् मरुधालयेश स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नाम् प्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयं भूरम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपि बं पुरस्तादद्यापि मज्जति महि किमहं करोमि इत्थं त्वदङ्घ्रियुगलौ शरणय्यतोऽस्य नानास्फुटा समभवः शिशुकोलरूपी सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथा स्वम् अभ्रे तथा विधमुदीक्ष भवन्तमुष्टैर्विस्मेरतां विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किठिरुत्थितो मे नासा पुटात् किमु भवेत् जितस्य माया
इत्थं विचिन्तयति धातरिशैलमात्र सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्था सत्यस्थिताश्रमुनया नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूय सोयाशयौ वपुलमूर्तिरवातरस्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तबालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलतः परिघूर्ण दक्ष्णा स्तोत्रोन्मुनीन् शिशरयन्नवतेरित्थत्वम् अन्तर्जलन् तदनुसङ्कुल्यनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलङ्कुलुषो कलुषोर्मिमालम् आविश्य भीषण रवेण रसातलास्थानाकम्पयन् वसुमतीमगवेशयस्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभोत्वम् आपासुकाणविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नामुत्साङ्कुराङ्गित इवाधिकपीवरात्मा उद्धूत घोर सलिला जलधेरुदञ्चन् क्रीडावराह स्वपुरीश्वर पाहि रोगात् हिरण्याक्षन्तावद्वरद भवदन्वेषण परं चरन्तं सावर्ते वयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधी नारद मुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमस्मिति तेनाभिगदितः न दन्त्वासौपासाविति समुनिना दर्शितपथो भवन्तौ सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगः इत्यहसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् मही दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयं मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्धुष्टव्यता रणालोकौत्सुक्यान् मिलति सुरसङ्गे द्रुतममो निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवो गदाघातात् भूमौ झटिति पतितायामः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुतौ स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विदुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्रन्तमुरुमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायस्सोऽयं तव चरणपातप्रमथितो गलद्रक्तो वक्त्रात् पददृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदया मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् वचि छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ स्तृगपि वदने चोदर इडा
ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यौ सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते समनुस्मृततावकङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्त्वदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे वपुराविष्कुरुषे स्म कर्दमाय सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द स्तुवते पुलकावृताय तस्मै मनुपुत्रेन्दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासन प्रभावादयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथ्येषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वच्चननोत्सुकोऽन्यवात्सीत् निजभर्तृगिराभवन्निषेवा निरतायामथ देवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशञ्जनन्ये कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन्
वदनु भजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोघः प्रख्यचित्तानुवृत्तिः भवति परमभक्ते सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मोह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तूदक्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगाधीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परम किमु बहुत्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम् दक्षो विरिञ्च तनयोतमनुस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितुषु स्वधाञ्च स्वाहं हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणे सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवसुरौगाः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द दैत्यं सहस्र कवचैः परितं सहस्रवत्सर तपस्समराभिलव्यैः पर्याय निर्मित तपस्समरौ भवन्तौ शिष्टैक कंकटममुन्य हतौ सलीलम् अन्वाचरन् नुपदिशन्नपि मोक्षधर्मं त्वन्भ्रातुमान् बदरिकाश्रम मध्यवात्सीः चक्रोथ ते शमतपोबलनिस्सहात्मा दिव्यान् गणा परिवृत्तम् प्रजिगायमारं कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्ष विशिकेर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां त्वयाथ जगदे मृदुहासभाजा बीत्या लमङ्गज वसन्त सुराङ्गना ओ मन्मानसन्त्विह जुषद्वमिति ब्रुवानः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शय स्वपरिचारक काटराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जुगुर्हुस्तपयैव सर्वासि गर्व शमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथान् च निशम्य चक्रः पर्याकुलो जनि भवन् महिमावमर्षात्
एवं प्रशान्त रमणीयतरावतार त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजन्धो नात्यादरतस्त्वयि त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्ध स भवत्तनुमेव शर्वं यज्ञे च पिशुने स्वसुतां व्यमानीत् क्रुद्धे समर्दितम् अखासत् सुकृतक्षीर्षो त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश उत्तानपाद नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितराम् अभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गता भू अङ्गे पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुव किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुसुतरां सुरुच्या दुस्तन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतस्तगतो निजाम्बां सापि स्वकर्म गति सन्तरणाय पुंसां त्वत्पादमेव शरणौ शिशवेश शंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः स्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्वित चित्तवृत्तौ बालस्वगर्भितमनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबल निरुच्छवसिते दिगन्ते देवार्थितस्त्वम् उद्यत करुणार्द्रचेताः त्वद्रूपचित्र सनिलीन मते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूष्मानमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्तवमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेन देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्यां शान्त्या प्रसन्न हृदया धनदादुपेता त्वद्भक्तिमेव सुदृढमावृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातो मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालन लोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय जातस्य ध्रुवकुल एव तुङ्गकीर्ते रङ्गस्य व्यजनी सुतः सवेन नामा
तद्दोष व्यथितमतिस्सराजवर्यस्त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यरूपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यरोत्सीत सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिरन्वश्यनेति त्वनिन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ सलभदशामनायिवेनः तन्नाशात् खल जनभीरुकैर्मुनित्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताभे परिमथितादथोरुदण्डा दुर्दण्डे परिमथिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदृष्टैः सूताद्यः परिणुत भाविभूरिवीर्यः वेनाद्या कवलित सम्पदन् धरित्रीम् आक्रान्ता निज धनुषा समामुकार्षीः भूयस्तान् निज कुल मुख्य वत्स युक्तैः देवाद्य समुचित चारु भाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दौ सुरभित नु मधुदुहस्त्वम् आत्माने यजति मखैस्त्वयि त्रिधामन् आरब्धे शततम वाचिमेधयागे स्पर्धालुष शतमख एत्यनीच वेषो हृत्वा स्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनो हरन्तं वह्नोतं मुनिवरमण्डले जुहुषो रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपु मैक्षथा स्वयं स्वम् तद्दत्तो वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्तं मुनिनिवहो हितानि संसन् ऐक्षिष्टात् सनकमुखान् मुनीन् पुरस्तात् विज्ञानो सनकमुखोदितन्दधानः स्वात्मानो स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमैवात गेहवासि पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरतादशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवं स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रमर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशिभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावद याचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन्दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां
प्रयास्यथेतिन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवातालय नाथ पाहि मां नमः पार्वतपतये हर हर महादेव। प्रियव्रतस्य प्रियपुत्र भूतादाग्निध्रराजा तुतितो हि नाभिः त्वां दृष्ट्वा निष्टदमिष्टमध्ये तवैव तुष्टीकृतयत्नकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञ स्वतुल्यसुतमर्थ्यमानः स्वयं च निश्चयमिति ब्रुवाणः तिरोदधावर्षि विश्वमूर्ते नाभिप्रियायामखमेरुदेव्यां त्वमंशतो भूषभाभिधानः अलोकसामान्य गुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः समेरुदेव्या तपोवनं प्राप्य भवन्यश्रेणी ततः किलानन्दपदं पदन्ते इन्द्रस्वदुत्कर्ष कृतादमर्षाद्वर्षनास्मिन् जनाभवर्षि यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन द्व्यदधासु वर्षम् जितेन्द्र दत्तान् कमनीं जयन्तीमथो त्वहन्नात्मरथाशयोऽपि अजीजनस्तत्र शुष्कन्तनूजां यशो क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योतमुनीन्द्रमध्ये विरक्तिभक्त्यान् विमुक्तिमार्गम् स्वयं ततः पारमहंस्य वृत्तिम् अधा जडोन्मतपिशाचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्ना महीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृताङ्गः कुटकाचलित्वं तापान् ममापाकरुवातनाथ सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।